ृशि शुद्धस्फटिकसन्निभं शुद्धस् पठिकसन्निभं देवं द्विभुजं वामनं स्मरेत् पद्मासनेवं देवेशं ज्वलत्कालनलाप्रख्यम्यटित्र कोटि समप्रभम् सूर्यकोटिप्रतीकाशं चन्द्रकोटि सुशीतलम् चन्द्रमण्डलमध्यस्थितं विष्णुमव्ययमच्युतं श्रीवत्सकौस्तु दिव्यरयत्न विभूषितम् पीताम्बरमुदाराङ्गम् विभूषितम् षोडशस्त्री परिवृतम् अप्सरोगन सेवितम् सनकादिमुनिगणैः सूयमानं समन्ततः ऋग्यजुर्षामधर्वन वेदै गीयमानं जनार्दनम् धिमिश्रान्न कबलं रुक्मपात्रिणे करे चिन्तये ध्वा मे साधकानां शममलम् सुधीः साधकानां प्रशतम् अन्नपानमनुत्तूर्ते चोदाया ध्यायेत्येव मदोक्षजम् अतिसुविमलगात्रम् रूपपात्रमन्नम् सुललितदधिकण्ठं पाणिना दक्षिणीना कलशम् अमृतपूर्णम् वामहस्ते ददान्नम् तरति सकलदुलकान् वामनं भवते य पुरस्ता आत्मनो दे पुनरावृत्ति वर्जितं आयुरा आरोग्यम ऐश्वर्यं लभते चा न संपदः इदं स्तोत्रं प्रातः काले द्विजोतम महाआक्लेशादन्न सिद्धर्तं ज्ञानसिद्धर्तमेवचा इति अथवा मनस्तोत्रं